इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका साधना शर्मा। प्रथमम् आङ्ग्ल नववर्षस्य शुभकामनाः। आदौ मुख्याः वार्ताः। केन्द्रीय मन्त्रिमण्डलेन डाई अमोनिया फॉस्फेट DAP इति उर्वरकेषु पोषकतत्त्वाधारितम् अर्थसाहाय्यं समेध्य ₹3,00,000 रूप्यकाणि प्रति मीट्रिक टन भार परिमितं कृतम्। केन्द्रीय मन्त्रिमण्डलेन प्रधानमन्त्री शस्य आगोप योजनायाः अर्थात् फसल बीमा योजना अथ पुनर्घटित ऋतु आधारितां शस्य आगोप योजनायाः च अनवरतं प्रवर्तनं निर्णीतम्। प्रशासनेन अद्यारभ्य वन नेशन वन सब्स्क्रिप्शन ONOS इति एकं राष्ट्रम् एका सदस्यता इति योजनायाः शुभारम्भः विहितः। भारत पाकिस्तानयोः मध्ये अद्य कारागारेषु स्थितानां बद्ध नागरिकाणां मत्स्यजीविनाम् अथ च परमाणु प्रतिष्ठान सौविध्यानां च सूचेः आदानं प्रदानं च जातम्। अपि च हॉकी इंडिया लीग इति स्पर्धामालिकायाम् अद्य सायं ओडिशायाः राउरकेलायां श्राची राढ बंगाल टाइगर्स इति दलं गो नासिका दलेन सह स्पर्धिष्यते। इदानीं वार्ताः विस्तरेण। केन्द्रीय मन्त्रिमण्डलेन डाई अमोनिया फॉस्फेट DAP इति उर्वरकेषु पोषकतत्त्वाधारितम् अर्थसाहाय्यं समेध्य ₹3,00,000 रूप्यकाणि मीट्रिक टन भार परिमितं कृतम्। अनेन कृषकेभ्यः समुचित मूल्ये DAP इति उपलब्धता सुनिश्चिता भविष्यति। सूचना प्रसारण मन्त्री अश्विनी वैष्णवः अवोचत् यत् अस्यान्तर्गतं यत् अतिरिक्तं भारं भविष्यति केन्द्र प्रशासनं तत् प्रदास्यति। मार्केट में अगर फेयर प्राइस देखते करीब 3,000 रूपए से ज्यादा में ये बैग मिलता 50 किलो का DAP फर्टिलाइजर का, लेकिन प्रधानमंत्री श्री नरेंद्र मोदी जी ने बहुत स्पष्ट तौर पे आज कैबिनेट में कहा है कि 1,350 रूपए में ही DAP का बैग मिलेगा और जो लोग किसानों को ठगने का प्रयास करते हैं वो लोग भी जान ले कि 1,350 रूपए से ज्यादा अगर किसी ने लेने की कोशिश की उनके अगेंस्ट राज्य सरकारें लीगल एक्शन ले। केन्द्रीय मन्त्रिमण्डलेन प्रधानमन्त्री शस्य आगोप योजनायाः अर्थात् फसल बीमा योजना अथ पुनर्घटित ऋतु आधारितां शस्य आगोप योजनायाः च अनवरतं प्रवर्तनं निर्णीतम्। मन्त्रिमण्डलोपवेशनानन्तरं वार्ताहरान् सम्बोधयता सूचना प्रसारण मन्त्रिणा अश्विनी वैष्णव वर्येण प्रोक्तं यत् एतदर्थम् आवंटित राशिः समेध्य ₹65,सहस्राधिक 15 रूप्यकाणि विहितः। तेन प्रोक्तं यत् अस्याः योजनायाः अन्तर्गतं आगोपितेषु कृषकेषु प्रतिशतं 88% लघवः सीमान्त कृषकाश्च सन्ति। प्रशासनेन अद्य आरभ्य वन नेशन वन सब्स्क्रिप्शन ONOS इति एकं राष्ट्रम् एका सदस्यता इति योजनायाः शुभारम्भः विहितः। अस्याः योजनायाः उद्देश्यं विद्यार्थिभ्यः सिंगल सब्स्क्रिप्शन प्लेटफॉर्म अर्थात् एकल सदस्यता ग्रहणस्य अन्तर्गतं शोधपत्राणि पत्रिकाः शैक्षणिक सामग्री च समेत्य व्यापकं डिजिटल इति अन्तर्जाल निहितानां ज्ञानस्य संसाधनानां निर्बाधोपलब्धता वर्तते। अस्याः योजनायाः पृथक् पृथक् स्थलेषु सदस्यता ग्रहणस्य आवश्यकता न भविष्यति अथ च ज्ञानं सर्वेभ्यः सुलभं भविष्यति। विश्वविद्यालयानां भारतीय प्रौद्योगिकी संस्थानानां प्राशासनिक साहाय्यं प्राप्तवताम् उच्च शिक्षण संस्थानानां च 80 लक्षाधिकैक कोटि विद्यार्थिनः अनया योजनया जगतः शीर्ष शोधपत्रिकासु प्रकाशितानि शोधपत्राणि द्रष्टुं सौविध्यं प्राप्स्यन्ति। एक अच्छा जर्नल एक्सेस कितनी कम रहती, इसलिए प्रधानमंत्री जी ने इसको एक नए स्वरूप में डाला है कि क्यों न हम सभी यूनिवर्सिटी अपने रिसोर्सेज को पूल कर ले, कॉमन करके जितने विश्व प्रसिद्ध जर्नल हैं उन सबको खरीदें, उनका सब्सक्रिप्शन करें और उसके बाद में देश भर में जितने भी हमारे एजुकेशनल इंस्टीट्यूशंस हैं उन सब में वो उपलब्ध हो जाए। इट्स अ वेरी इंटरेस्टिंग थॉट एंड दिस हैज लेड टू द 6,000 करोड़ प्रोग्राम फॉर वन नेशन वन सब्सक्रिप्शन।
अवधेयं यत् केन्द्रीय मन्त्रिमण्डलेन गतवर्षे नवम्बर मासस्य 25 दिने वन नेशन वन सब्स्क्रिप्शन इति एकं राष्ट्रम् एका सदस्यता इति योजना स्वीकृता आसीत्। अस्याः योजनायाः प्रथमे चरणे विविध विषय सम्बद्धानि 413 सहस्राणि अन्ताराष्ट्रियपत्राणि च सम्मिलितानि सन्ति। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। समम् एव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूस् ऑन् एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। भारत पाकिस्तानयोः मध्ये अद्य कारागारेषु स्थितानां बद्धनागरिकाणां मत्स्यजीविनाम् अथ च परमाणु प्रतिष्ठान सौविध्यानां च सूचेः आदानं प्रदानं जातम्। राष्ट्रपतिः द्रौपदी मुर्मुः, उपराष्ट्रपतिः जगदीप धनखडः, प्रधानमन्त्री नरेन्द्र मोदी च अद्य नववर्षस्य अवसरे जनेभ्यः अभिवादनं कृतवन्तः। जनसम्पर्क माध्यमेन राष्ट्रपतिः मुर्मुः नागरिकाणाम् उज्ज्वल भविष्यस्य निर्माणार्थं मिलित्वा कार्यं कर्तुं स्वस्य प्रतिबद्धताम् उक्तवती। उपराष्ट्रपतिः धनखडः नववर्षं देशस्य गणतन्त्र यात्रायां महत्वपूर्णः पदक्षेपः इति वर्णितवान्। नववर्षे नागरिकाणाम् उत्तम स्वास्थ्यस्य समृद्धेश्च काममानः प्रधानमन्त्री नरेन्द्र मोदी आशां प्रकटितवान् यत् अस्मिन् वर्षे सर्वेषां जीवने नूतनावकाशाः, सफलताः, अनन्तसुखं च आनेष्यति। रक्षामन्त्रालयेन युद्धनीतिः प्राविधिक प्रगतिं च वर्धापयितुं 25-द्विसहस्र वर्षं परिष्कार वर्षं घोषितम्। रक्षामन्त्रालयेन रक्षाक्षेत्रे वर्तमानान् भाविनश्च परिष्कारान् प्रोत्साहयितुं 25-द्विसहस्रं वर्षं परिष्काराणां वर्षं घोषितम्। रक्षामन्त्री राजनाथ सिंहः गतदिने रक्षामन्त्रालयस्य सर्वैः सचिवैः सह महत्वपूर्णम् उपवेशनं कृतवान्। श्रीसिंहः विश्वासं प्रकटितवान् यत् परिष्काराणां वर्षं सशस्त्रबलानाम् आधुनिकीकरणस्य यात्रायां महत्वपूर्णः पदक्षेपः भविता। एतत् लक्ष्यं प्राप्तुम् अनेकानि क्षेत्राणि अभिज्ञातानि, यत्र 25-द्विसहस्र वर्षे मुख्यतया ध्यास्यन्ते। 25-द्विसहस्रतमस्य वर्षस्य नववर्षस्य स्वागतं सम्पूर्णेऽपि विश्वस्मिन् महता हर्षेण भव्यतया च सह आमान्यते। विश्वस्मिन् उल्लासेन, उत्साहेन, अग्निक्रीडनकैः, सांस्कृतिककार्यक्रमैः, सुखेन च सह नववर्षस्य स्वागतं कृतम्। भारतं पारम्परिक हर्षेण, धार्मिक भावेन च सह नववर्षस्य स्वागतं करोति। राजधान्यां दिल्ली नगरस्य बिरला मन्दिरे झण्डेवालान् इत्यादिषु विविधेषु मन्दिरेषु प्रातः आरार्तिक्ये भागं ग्रहीतुं देवतानाम् आशीर्वादं च प्राप्तुं जनाः उपस्थिताः सन्ति। हॉकी इंडिया लीग इति स्पर्धामालिकायाम् अद्य सायं ओडिशायाः राउरकेलायां रांची राड बंगाल टाइगर्स इति दलं गो नासिका दलेन सह स्पर्धिष्यते। हैदराबाद तूफान इत्यनेन दलेन गतदिने डेल्ही एसजी पाइपर्स इति दलं शूट आउट माध्यमेन 5-4 अंकान्तरालेन पराजित्य अतिरिक्तम् अंकम् अधिगतम्। अन्ते पुनरेकवारं मुख्याः वार्ताः। केन्द्रीय मन्त्रिमण्डलेन डाई अमोनियम फॉस्फेट DAP इति उर्वरकेषु पोषकतत्त्वाधारितम् अर्थसाहाय्यं समेत्य 3,500 रूप्यकाणि प्रति मीट्रिक टन भारपरिमितं कृतम्। केन्द्रीय मन्त्रिमण्डलेन प्रधानमन्त्री शस्य आगोप योजना अथ पुनर्घटित ऋतु आधारित शस्य आगोप योजनायाश्च अनवरतं प्रवर्तनं निर्णीतम्। प्रशासनेन अद्यारभ्य वन नेशन वन सब्स्क्रिप्शन ONOS इति एकं राष्ट्रम् एका सदस्यता च इति योजनायाः शुभारम्भः विहितः। अपि च हॉकी इंडिया लीग इति स्पर्धामालिकायाम् अद्य सायं ओडिशायाः राउरकेलायां रांची राड बंगाल टाइगर्स इति दलं गो नासिका दलेन सह स्पर्धिष्यते इति वार्ताः।